नमः। जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्थेषु अभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोत्तरपरमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुः अहो रसिकाः भुवि भावुकाः। श्रीगुरुभ्यो नमः। हरिः ओम्। एकैकशोऽङ्गानि धिया अनुभावयेत् पादादि यावत् हसितं गदाभृतः जितं जितं स्थानमवोक्ष्यधारयेत् परं परं शुद्ध्यति धीर्यता यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे द्रष्टरि भक्तियोगः तावत् स्थवीयः पुरुषस्य रूपं क्रियावसाने प्रयतः स्मरेत स्थिरं सुखं चासनमस्थितो यतिर्यदा जिहासुः इमम् अङ्गलोकं काले च देशे च मनो न सज्जेत् प्राणान्नियच्छेन्मनसा जितासु मनश्च बुद्ध्या अमलया नियम्य क्षेत्रज्ञ एतां निनयेत् तम् आत्मनि आत्मानमात्मनि अवरुध्य धीरः लब्धोपशान्तिः विरमेत कृत्यात् न यत्र कालो अनिमिषप्रभुः प्रभुः कुतो नु देवाः जगतां य ईशिरे न यत्र सत्त्वं नरजस्तमश्च न वै विकारो न महान् प्रधानम् अनन्तरं पुनः उच्यते एवम् उत्क्रान्तः ज्ञानी यं लोकम् आप्नोति तम् इतरलोकेभ्यः व्यावर्तयति। अर्थात् ज्ञानी पुरुषः यदा अर्थात् ज्ञानी जीवः यदा अस्मात् देहात् उत्क्रामति तदनन्तरं सः कं लोकं प्राप्नोति। सः यं लोकं प्राप्नोति स तु लोकः इतरलोकेभ्यः अत्यन्तं विलक्षणः। अर्थात् स च लोकः वैकुण्ठलोकः। वैकुण्ठलोकस्य इतरलोकस्य च महान् व्यत्यासो वर्तते इत्युच्यते। न यत्र कालः अनिमिषप्रभुः तदुक्तं यत्र यत्र ज्ञानी गच्छति किल सः लोकः कथं भवति यस्मिन् लोके अनिमिषप्रभुः अनिमिषाः देवाः अनिमिषाः देवाः अर्थात् अनिमिषाणां रुद्रादिदेवानां प्रभुः कालः वायुः न प्रभुः स्वशक्तेः उद्बोधकः। सः कालः अत्र न यत्र कालः अनिमिषप्रभुः इति उक्तम्। अत्र रुद्रादीनां प्रभुः भवति कालः इत्युक्तम्। कालः नाम कः? वायुः इत्यर्थः। कालशब्दस्य वायुवाचकत्वं वर्तते वा? वर्तते। हरिश्च प्रगतिश्चैव ब्रह्मवायु तथैव च इति कालशब्दवाच्यत्वं हरेः वर्तते, प्रकृतेर्वर्तते, ब्रह्मणः वर्तते, वायोः वर्तते। अतः सः रुद्रादिदेवानाम् अनिमिषाणां प्रभुः कालः वायुः न प्रभुः स्वशक्तेः उद्बोधकः न। तत्र वायोः अपि सामर्थ्यं नास्ति। ये रुद्रादयः देवाः जगताम् ईशिरे
ಜಗಂತಿ ಸ್ವಸ್ವಕಾರ್ಯೇಷು ಪ್ರವರ್ತಯಾಮಾಸುಃ ತೇ ದೇವಾಃ ನ ಪ್ರಭವಂತಿ. ಅರ್ಥಾತ್ ರುದ್ರಃ ವರ್ತತೆ, ಅಯಂ ರುದ್ರಃ ಕಿಂ ಕರೋತಿ ಸಂಹಾರಂ ಕರೋತಿ ಇತಿ ಅಸ್ಮಾಭಿರುಚ್ಯತೆ. ಏವಂಚ ಸಂಹಾರಂ ಕರೋತಿ ರುದ್ರಃ ಇತ್ಯುಕ್ತೆ ಕಿಂ ಮೋಕ್ಷೇಪಿ ಸಂಹಾರಕರ್ತೃತ್ವಂ ಶಿವಸ್ಯ ವರ್ತತೆ ವಾ ಇತಿ ಚೇತ್ ನ ನ ತತ್ರ ಸೂರ್ಯೋ ಭಾತಿ ನ ಚಂದ್ರಮಾಃ ನ ನಕ್ಷತ್ರಾಣಿ ಇತ್ಯಾದಿ ಭಗವದ್ಗೀತಾಯಾಮಪಿ ಉಕ್ತಂ. ಗೀತಾಯಾಮಪಿ ಭಗವದ್ಗೀತಾಯಾಮ್ ಏತದೇವ ಉಕ್ತಂ. ಶ್ಲೋಕಃ ಕಃ ತತ್ರ ಭಗವದ್ಗೀತಾಯಾಂ ನಾದಿತ್ಯಃ ನ ಚಂದ್ರಮಾಃ ತತ್ರ इति भगवद्गीतायामपि श्रीकृष्णः तदेव उक्तवान्. अतः वैकुण्ठलोके संहारकर्तृत्वं रुद्रस्य वर्तते. ब्रह्माण्ड अन्तः एव. अयं वैकुण्ठलोकः ब्रह्माण्डात् बहिर्भूतः. तस्मिन् लोके किं रुद्रस्य अथवा वायोः विभिन्नकर्तृत्वं वर्तते वा? नास्ति इति उक्तम्. न यत्र कालो निमिषप्रभुः प्रभुः कुतो नु देवा जगतां ईशिरे. जगतां देवाः अत उच्यते ये देवाः रुद्रादयः वर्तन्ते जगताम् ईशिरे स्वस्वकार्येषु जगन्ति प्रवर्तयामासुः ते देवाः न प्रभवन्ति. ब्रह्माण्डान्तः ये देवाः स्वकीयं कार्यं कुर्वन्ति अन्यान् नियमयन्ति तेऽपि देवाः मोक्षे न समर्थाः न किमपि तत्र कर्तुम् अर्हन्ति न प्रभवन्ति इति उक्तम्. कुतः अन्यस्य अवकाशः? तदेव उच्यते. एवञ्च रुद्रं समाश्रिता देवाः रुद्रो ब्रह्माणमाश्रितः इति वर्तते. एवञ्च सर्वेषु देवेषु अयं रुद्रश्रेष्ठः. रुद्रादपि उत्तमो वर्तते वायुः. एवञ्च वायोः वैकुण्ठलोके सामर्थ्यं नास्ति, रुद्रस्य सामर्थ्यं नास्ति इति यदि वयं ब्रूमः तर्हि अन्येषां देवानां का कथा? किं वक्तव्यं वा? इन्द्रः अस्मिन् लोके वृष्टिकर्ता इति उच्यते. किं वैकुण्ठलोकेपि इन्द्रः एव वृष्टिं करोति वा? नैव, इन्द्रः नास्ति एव. तदेव उच्यते न यत्र कालो अनिमिषप्रभुः कुतो नु देवा जगतां ईशिरे न यत्र सत्त्वं न रजस्तमश्च. एवञ्च ब्रह्माण्डान्तः पुनः रजोगुणः वर्तते, तत्प्रभावः वर्तते. तमोगुणः सत्त्वगुणः इत्यादि गुणत्रयः कुत्र वर्तन्ते? अस्मिन् लोके वर्तन्ते गुणाः. परन्तु वैकुण्ठलोके गुणत्रयाणां प्रवेशावकाशो नास्ति. सत्त्वगुण रजोगुण तमोगुणाः वैकुण्ठलोके न भवन्ति. अत्र अस्माभिः यत् शरीरं धृतमस्ति एतत् शरीरं प्रकृत्या निर्मितं वर्तते. प्रकृतिमध्ये त्रयोपि गुणाः वर्तन्ते. अतः अस्माकं यत् शरीरं वर्तते तत् गुणत्रयविशिष्टं शरीरम्. अत एव अस्माकं मनसि सत्त्वगुणः रजोगुणः तमोगुणश्च वर्तते. अतः यदा सत्त्वगुणः जागर्ति तदा किञ्चित् शुभकार्यं कुर्मः. यदा रजोगुणः जागर्ति तदानीं कामक्रोधादयः भवन्ति. एवं क्रमेण अत्र लोके भवन्ति. परन्तु एवञ्च गुणानां प्रभावः अत्र लोके वर्तते. तदेव भगवद्गीतायां श्रीकृष्णेन उक्तम्. अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः. श्री भगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः
महाशनो महापाप्मा विध्येनमिह वैरिणम् इति उक्तवान्। अतः वैकुण्ठलोके किम् एते गुणाः स्वकीयं सामर्थ्यं किं प्रदर्शयन्ति नैव। तत्र गुणानाम् अवकाशो न। तदेव उच्यते न यत्र सत्त्वं न रजस्तमश्च। एवञ्च यस्मिन् स्थाने सत्त्वादिगुणत्रयं च स्वशक्तिप्रकाशकं न भवति। अनन्तरं न वै विकारो न महान् प्रधानं विकारो वै भूत इन्द्रियात्मक विकारः एवं अहंकारतत्त्वं भूतेन्द्रिय विकारः पंचभूतानां विकारः भवति। अयं देहः इदं शरीरं तत्र गुणविकारः नास्ति। अहंकारतत्त्वं वर्तते वा वैकुण्ठलोके? नो, नास्ति। महान् महत्तत्त्वं वर्तते वा? न। प्रधानं प्रगतितत्त्वं नास्ति। एवञ्च जरादि स्वधर्म आपादिकाः न भवन्ति इत्यर्थः। यदि प्रकृतेः कार्यं यदि भवति, प्रकृतितत्त्वं यदि भवति वैकुण्ठलोके, तदानीं किं भवति? अस्माकं बाल्यावस्था भवति, यौवनावस्था, अनन्तरं वृद्धाप्यं भवति, अवस्था अपि अस्माकं भवति। एतत् सर्वं वैकुण्ठलोके विद्यमानानां जीवानां सन्ति किम्? एकप्रकारका स्वरूपदेहवन्तः। प्राकृत न खलु भगवतः प्रकृतो जातु देहः इति उक्तम्। अत एव उक्तं न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानम्। किं तत् स्थानम् इति चेत् एवं ज्ञातं किल एतत् सर्वम्। अनन्तरं विशेषविचारः एवं वर्तते। अत्र विशेषविचारः अयमेव। न यत्र कालो अनिमिषप्रभुः इति वर्तते। अत्र कालः नाम वायुः इति उक्तम् अस्माभिः आचार्यैः भागवततात्पर्ये। कालो नाम वायुः। एवञ्च यतः कालः न भवति इति वक्तुं न शक्यते। कालस्य नित्यत्वं सर्वत्र व्याप्तत्वं वर्तते। एवञ्च वैकुण्ठलोके कालः नास्ति इति कथं वक्तुं शक्यते भोः? अतः अन्यैः कालो नाम कालः इति उक्तं, वैकुण्ठलोके कालः नास्ति। हरे नमः, कथं वक्तुं शक्यते भोः? इदानीं भगवान् अस्माकं दृष्टिगोचरः सम्पन्नः इति यदि उच्यते, इदानीं नाम अस्मिन् काले इत्यर्थः। एवञ्च कालः वर्तते सर्वत्र, नित्यत्वं भगवदधीनत्वं कालः एवं किल। अतः अत्र न यत्र कालः इति उक्तम्। अत्र कालोऽपि वैकुण्ठलोके नास्ति इति कथं वक्तुं शक्यते? अतः आचार्यैः अत्र उच्यते कालो नाम वायुः। भौतिकवायुः भूतवायुः इति यद्वर्तते, अयं वायुः तत्र नास्ति। भूताभिमानी वायुरपि नास्ति। अतः वायुः इति तत्र अर्थः। कथं ज्ञायते इति चेत् हरिश्च प्रकृतिश्चैव ब्रह्मवायु तथैव च सुपर्णशेषरुद्राश्च शक्रः सूर्य यमौ अपि अग्निः यमः अग्निर्यमा अनुदश्चैव कालशब्देरितः क्रमात् इति उक्तम्। अतः कालशब्दवाच्यत्वम् एतेषां सर्वेषां वर्तते। अतः अत्र न यत्र कालः इत्यस्य वायुः इत्यर्थः स्वीकरणीयः। पूर्वोक्ताः तु अपरोक्तानां प्रभवः सर्वशः मथा इति उद्दामसंहिता इति कश्चन ग्रन्थः वर्तते। उद्दामसंहितायाम् एतदुक्तम्। मध्वाचार्यैः एतत् सर्वं सङ्गृहीतम् आसीत्। अनन्तरं किं कृतं? यदा the Mughals came to India and they destroyed all types of
our manuscripts. अतः कापि संहिता न उर्वरिता इदानीम्. इदानीं रुद्रस्य अत्र ग्रहणं कृतम् अस्माभिः. न यत्र कालो निमिषप्रभुः कुतो नु देवा जगतां यईशिरे इति वर्तते. जगतां देवाः रुद्रादयः इति अस्माभिरुक्तम्. इन्द्रः कुतः अत्र न गृहीतः इति चेत् अतः अत्र उच्यते चशब्देन शक्रः स्वीकरणीयः. अतः शक्रोपि अत्र वैकुण्ठलोके शक्रस्य आधिपत्यं नास्ति इति अर्थः. अनन्तरं तत्र न यत्र सत्त्वं अनन्तरं यमस्य अनुजः यमानुजः शनैश्चरः सोऽपि तत्र नास्ति इत्यर्थः. अत्र आद्यस्यैव युवशब्दस्य हरिरेव मुख्यतः कालशब्देरितो न तथा अन्यः इत्यर्थः. अत्र हरिश्च प्रकृतिश्चैव इति उक्तम्. अत्र प्रकृतिश्चैव इति हरिश्च इति मुख्यतः कालशब्दवाच्यत्वं कस्य वर्तते? वायुः अपि कालशब्दवाच्यः यदि भवति, अनन्तरं सुपर्णः, शेषः, रुद्राः, शक्रः, सूर्यः, यमः, अनुदः इति उक्तं. यमानुदः इत्यस्य शनैश्चरः अनुजः इत्यर्थः. अनुजश्चैव, अनुदः इति न अनुजश्चैव इति भवेत्. तत्र कालशब्दस्य मुख्यवाच्यत्वं कस्य एवं चेत् हरेरेव. हरिः मुख्यतः कालशब्दवाच्यो भवति. अतः हरिश्च प्रकृतिश्चैव इति एवकारः तत्र अन्वेति. हरिरेव मुख्यतः कालशब्देरितः न तथा अन्यः इत्यर्थः. द्वितीयस्य तु त एव कालशब्देरिताः न तथा प्रसिद्धकालः इत्यर्थः. तृतीयस्य पुनः क्रमादेव इति अत्र सम्बन्धः. एवञ्च सुपर्णशेषादेरपि कालशब्दवाच्यत्वात् वाच्यत्वकथनं मूले अनिमिषाम् इति यत् कालबहुत्वम् उक्तं तदुपादनाय. अतः सुपर्णशेषादिरपि कालशब्दवाच्यत्वम् अतएव उक्तम् अत्र. एवम् अनिमिषम् इत्यस्य त्रिविक्रमा अत्र स्वारस्यं किं नाम न यत्र कालः अनिमिषप्रभुः इति वर्तते. अत्र स्वारस्यं कालशब्दस्य वायुः इत्यर्थः मध्वाचार्यैः लिखितः. अत्र प्रसिद्धकालः नैव स्वीकरणीयः, यतः कालः वैकुण्ठलोकेऽपि भवति इति. अतः एव भागवते अत्र अनिमिषप्रभुः कालः अत्र न प्रभुः इति उक्तम्.
अनिमिष इत्यस्य अनिमिष इत्यस्य अर्थः कः? देवाः इत्यर्थः। अमरा निर्जना देवा त्रिशायुधासुरा सुपर्वाणः सुमनता त्रिदिवेशा योगदः आदितेयादिविशदो लेखा इति नन्दना आदित्यारुभो स्वप्ना अमर्त्यामृतान्धतः बर्हिर्मुखा कृतभुजो गीर्वाणा दानवारया सुन्दारका देवतानि अमनिषाः ಅಂತ ಬರುತ್ತೆ. अतः एवञ्च अत्र स्वारस्यकथनार्थमेव अनिमिषप्रभुः इति उक्तम्. अनिमिषाः देवाः, देवानां प्रभुः अयं वायुः. वायुरपि कालः नाम वायुः अत्र नास्ति इति उक्तम्. यदि कालः एव नास्ति इति वक्तव्यं स्यात् तर्हि अनिमिष इत्यस्य अर्थः कः? एकवारं यदि अस्माकं यत् अक्षिपटलं वर्तते, एतत् त्रिविक्रमः अत्र पश्यतु स्वारस्यम्, अक्षिपटलं वर्तते किल, एवं यदि क्रियते निमेषः इति उच्यते. जानामि किमर्थम् अनिमिषः. अतः एवं यदि क्रियते, देवानां कथं वर्तते, मनुष्याणाम् एवं भवति. देवानां पुनः अक्षिपटलस्य निमीलनं न भवति. न भवति, नास्ति कदाचित्. एवमेव भवन्ति इति उक्तम्. आम्, श्रुतं बहु प्रसिद्धम्. अस्माभिः एकवारं यदि एवं क्रियते तर्हि निमिषः इति, तदेव तत्कालं स्वीकृत्य एव निमेषः इति अस्माभिः प्रयोगः क्रियते. निमेषः अतः एवञ्च अनिमिषप्रभुः इति उक्तम्. अतः काल अनिमिषाः देवाः इति तत्र निमिषशब्दस्य प्रयोगादेव कालं सूचयित्वा अनिमिषाणां देवानाम् अयं कालः नाम वायुः तत् स्वीकरणीयः, प्रसिद्धकालः तत्रापि. यतः देवाः अनिमिषाः तत्रापि भवन्ति, वैकुण्ठलोकेपि मुक्तदेवाः भवन्ति ततः. अतः परन्तु अस्मिन् श्लोके किं लक्ष्यं वर्तते इत्युक्ते उल्लेखनं कस्य? लब्ध उपशान्तेः उल्लेखनं वा? पूर्वश्लोके लब्ध उपशान्तिर् यत् व्याख्यानं भवति तत्र अस्मिन् श्लोके अपि प्रचलति वा? नैव. इदानीं मोक्षः कथं वर्तते इत्येव उपवर्ण्यते सर्वत्र इदानीं. यतः ज्ञानी भवति किल, ज्ञानिनां कः लोकः उपलभ्यते, मोक्षः उपलभ्यते. स च मोक्षः कीदृक्स्वरूपः इति इदानीं तस्य वर्णनम् इदानीं क्रियते. तदुक्तम्. अनन्तरं परं पदं वैष्णवमामनन्ति तद्यन्नेति नेति इत्यत्. परं पदं वैष्णवमामनन्ति तद्यन्नेति नेति इत्यतद् उत्सिसृक्षवः विसृज्य दौरात्म्यमनन्यसौहृदाः हृदोपगुह्यापुरम् आपुः अमुं पदे पदे इति. हृदोपगुह्या आपुः अमुं पदे पदे इति उक्तम्. एवं चेत् तस्य लोकस्य नामधेयं किं? कः सः लोकः इति चेत्
परं पदं वैष्णवमामनन्ति चिन्तनीयस्य विष्णोरेव सर्वोत्तमत्वे इदानीं प्रमाणं प्रदर्शयन्ति स एव विष्णुः अस्माभिः उत्तमोत्तमः इति उच्यते सर्वोत्तमः कः श्रीकृष्णः विष्णुः इति उच्यते ज्ञातं वा अत्र सारस्यं किं ज्ञातं वा अत्र किं भवति मोक्षो नाम कः मोक्षो नाम विष्णुलोकः ज्ञातं वा मोक्षो नाम विष्णुलोकः शिवलोकं प्रति कः गतवान् रावणः गतवान् इन्द्रजित् गतवान् सर्वे राक्षसाः शिवलोकं प्रति गतवन्तः बहवः दैत्याः शिवलोकं प्रति गतवन्तः शिवेन साकं सम्भाषणं कृतवन्तः अनन्तरं भूमिं प्रति प्रत्यागताः एवञ्च ये शिवलोकं प्रति गताः आसन् ते पुनः प्रत्यागताः किल अतः शिवलोकः न पुनः मोक्षः यतः मोक्षं प्रति ये गच्छन्ति न स पुनरावर्तते इति वर्तते आवृत्तिर्नास्ति इति उक्तम् एवञ्च शिवलोकस्य यदि मोक्षत्वं तर्हि पुनरावर्तनं कथं भवति अत एव मोक्षो नाम विष्णुलोकः इति उक्तम् विष्णुलोकः यदि मोक्षो भवति अर्थात् विष्णुलोकं प्रति ये गच्छन्ति ते पुनः नैव आगमिष्यन्ति अतः विष्णुलोकः इति मोक्षः विष्णुलोकः इत्युक्तत्वात् विष्णोरेव सर्वोत्तमत्वं सिद्धम् यतः मोक्षो नाम विष्णुलोकः एवञ्च विष्णुः सर्वदा तत्र तिष्ठति इति उक्तम् एवञ्च मोक्षस्वामित्वं कस्य विष्णोः एवञ्च यदि विष्णुलोकः मोक्षः भवति तर्हि विष्णोः सर्वदेवोत्तमत्वं सिद्धम् इति उच्यते एवं किल सुलभरूपेण विष्णोः सर्वोत्तमत्वं सिद्धम् इति अत एव अत्र उच्यते भागवते परं पदं वैष्णवमामनन्ति परं पदं भगवद्गीतायाम् उक्तं गीतायां किम् उक्तं पदं किम् अनामयं पदं गच्छन्ति इति उक्तम् एवं किल अनामयं परं पदं गच्छन्ति इत्यस्य अर्थः कः गीतायां विष्णुस्थानं विष्णुलोकः इति शङ्कराचार्यैरेव उक्तं तत्र मद्गत्वा न निवर्तन्ते तद्धाम परमं मम तत्र तदपि वर्तते नैव यत्र लोकस्य नाम्नः उल्लेख एव नास्ति यत्र पदं गच्छन्त्यनामयम् इति वर्तते पदं गच्छन्ति अनामयम् ज्ञानिनः अनामयं पदं गच्छन्ति इति वर्तते शङ्कराचार्यैः किं लिखितं तत्र विष्णुलोकं गच्छन्ति इत्येव लिखितं तैः भाष्ये तथैव लिखितं यद्यपि तत्र कस्य लोकः इति व्यक्तेः उल्लेखः न कृतः यद्यपि पदं गच्छन्त्यनामयम् इत्येतावदेव वर्तते अनामयं पदं गच्छन्ति अनामयं स्थानं गच्छन्ति पुनः न निवर्तन्ते एवं चेत् पदं नाम किं स्थानं किं तत्स्थानं पुनरावृत्तिरहितं स्थानं किम् इति चेत् शङ्कराचार्यैः भाष्ये भगवद्गीता भाष्ये उक्तम् अनामयं पदं विष्णुलोकम् इति लिखितं तैः तदैव लिखितम् अतः तदेव अत्र उच्यते पदं परं पदं कस्य परं पदं किं भवति अत्युत्तमं स्थानं किं वैकुण्ठं
वैष्णवम् आमनन्ति विष्णुलोकः इति वदन्ति आमनन्ति इत्यस्य अर्थः कः वेदाः परम् आमनन्ति सर्वोत्तमं प्रतिपादयन्ति परं पदं यद्वैष्णवं पदं विष्णुसम्बन्धिस्वरूपं नेति नेति इत्याद्याः वेदाः तद्यन्नेति नेति इति तद्नेति नेति उत्सृशिक्षवः तदेव उक्तम् एवञ्च नेति नेति इत्याद्याः वेदाः यद्वैष्णवं पदं विष्णुसम्बन्धिस्वरूपं परम् आमनन्ति सर्वोत्तमं प्रतिपादयन्ति तत्तदेव उक्त आत्मशब्दवाच्यं चिन्तनीयम् उक्तम् स वा एष आत्मा नेति नेति इति यद्यपि उपनिषद्वाक्यम् एवं वर्तते नेति नेति किं स वा एष आत्मा नेति नेति इत्यादि वाक्यानां तात्पर्यं दर्शयति उत्तरत्र उत्सिसृक्षवः इति उक्तम् अतः उत्सिसृक्षवः तद्ब्रह्म तस्माद् अन्यद् आत्मकृत्यादि तदुत्सिसृक्षवः न सर्वोत्तमम् इति त्यक्तुकामाः उत्सृशिक्षवः इत्यस्य अर्थः कः त्यक्तुकामाः अतः तत् उत्सिसृक्षवः न सर्वोत्तमम् इति त्यक्तुकामाः अनेनैव आत्मा प्रकृतिवत् न तत्कार्यवत् न तदभाविमच्च न किन्तु सर्वोत्तम एव इति तद्वाक्ययोजनां सूचयति एवञ्च अनेन स वा एष आत्मा नेति नेति इत्यत्र आत्मा इत्यस्य अर्थः कः इति चेत् अनेनैव एषः आत्मा नेति नेति न इति न प्रकृतिवत् न प्रकृतिकार्यवत् नेति पुनः प्रकृतिवत् न नेति प्रकृतिकार्यवदपि न एवञ्च प्रकृति अभिमानिनः सन्ति देवाः तद्वत् न तदभिमानिवच्च न नेति नेति आत्मा किन्तु सर्वोत्तम एव इति तदुपनिषद्वाक्यस्य अयमेव अर्थः स वा एष आत्मा नेति नेति इत्यस्य स वा एषः आत्मा सर्वत्र व्याप्तः परिपूर्णः सकलगुणपरिपूर्णः सर्वदोषविदूरः अतः स एव आत्मा नेति नेति प्रकृतिवत् न प्रकृत्यभिमानिवत् न अनन्तरं प्रकृतिकार्यवत् न सः आत्मा सर्वोत्तमः नन्येतद् उत्सिसृक्षवः इति हिरण्यगर्भस्तमवर्तताग्र इत्यादौ विरिञ्चादेरपि सर्वोत्तमतया अभिहितत्वात् इत्याशङ्कायां वेदस्य अयमभिप्रायो वर्तते इति उत्तरत्र प्रदर्शयति विसृज्य दौरात्म्यम् अनन्यसौहृदाः इति उक्तम् विसृज्य दौरात्म्यम् अनन्यसौहृदाः ये वेदान् दौरात्म्यं दुष्टप्रकृतीनाम् आपाततः प्रतीयमानं हिरण्यगर्भादिकं विसृज्य त्यक्त्वा पदे पदे हिरण्यगर्भादि सर्वपदेषु अमुं विष्णुम् उपगूह्य अवाच्यतया अभिप्रेत्य अनन्यसौहृदाः न अन्यस्मिन् सौहृदं स्वारस्यं येषां ते अनन्यसौहृदाः तथा भूताः सन्तः सुहृदाः महातात्पर्येण अमुम् एव विष्णुमेव आपुः प्रतिपादितवन्तः ते आमनन्ति इत्यर्थः तदेव उक्तं नेति नेति इत्याद्या वेदाः परम् आमनन्ति
सर्वोत्तमं प्रतिपादयन्ति इति उक्तम्। अत्र वेदाः योग्य उपमया वर्णिताः। अत्र योगिनोऽपि अतद्ब्रह्मान्यत् सांसारिकदुःखम् उत्सिसृक्षवः अर्थात् त्यक्तुकामाः दौरात्म्यं दुरात्मनाम् अजितमनसां सम्बन्धि रागादिकं विसृज्य अनन्यसौहृदाः सन्तः हृदा मनसा अमुं भगवन्तं श्रीकृष्णं विष्णुं पदे पदे क्षणे उपगुह्य परिरभ्य अर्थात् ध्यात्वा आपुः प्राप्तवन्तः प्रापुः इत्यर्थः। परं पदं वैष्णवमामनन्ति तद्यन्नेति नेति इत्यत् इति उत्सिसृक्षवः विसृज्य दौरात्म्यम् अनन्यसौहृदाः हृदोपगुह्य परं उपगुह्य आपुः अमुं पदे पदे इति उक्तम्। यथा कालादिकृत उपद्रवः हरेः नास्ति तथा हरिलोकस्यापि विष्णुलोकस्यापि कालादिकृत उपद्रवः नास्ति। अतः तत्परं पदम् इति उक्तम्। यत् भगवतः सम्बन्धात् लोकोऽपि तादृग्महिमा प्राप्तः स विष्णुः किं महिमा इति चेत् यन्नेति इति उक्तम्। वैष्णवम् इत्यनेन प्रस्तुतः विष्णुः यम् इत्युच्यते। परं पदं वैष्णवम् आमनन्ति तद्यन्नेति नेति इति अतत् उत्सृक्षवः। अतत् तस्मात् ब्रह्मणः इतरत् अतत् उत्सृक्षवः इत्यस्य अर्थः कः? अतत् नाम भगवद् ब्रह्मा वर्तते किल, ब्रह्मणः इतरत् किम्? अयं प्रपञ्चः संसारलक्षणं दुःखम् उत्सिसृक्षवः त्यक्तुकामाः के मोक्षाधिकारिणः विशिष्टाधिकारिणः यं विष्णुं किमिति उपासन्ते? विष्णुं नेति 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 प्रकृतिवत् न, प्रकृत्यभिमानिवत् न, प्रकृतिकार्यवत् न, पृथिव्यादिवत् न, आकाशादिवच्च न। तत्कारणम् आकाशादिकारणं किं? महत्तत्वं महदादिवत् न। महत्तत्वस्य अभिमानी कः? वायुः ब्रह्मा तदभिमानिवच्च न इति उपास्य दौरात्म्यं दुरात्मानः के? असुराः। एवञ्च दुरात्मनाम् असुरप्रकृतीनां यश्च स्वभावः वर्तते दौरात्म्यं विद्यमानं संसार दुःखं तादृश दुःखं विसृज्य दौरात्म्यं विसृज्य अर्थात् संसार दुःखं विसृज्य अनन्यसौहृदाः अनन्यभक्ताः सन्तः अधिकारिणः हृदा निरतिशयस्नेहलक्षण भक्त्या अत्यन्तभक्त्या अनन्यभक्त्या भक्त्या त्वनन्यया शक्यः अहमेवं विदोर्जुन इति उक्तम्। अनन्यभक्त्या उपगुह्य इत्यस्य अर्थः कः? पदे पदे मनसा निरन्तरं परिरभ्य भगवन्तं
मनसा निरन्तरं भगवतः ध्यानं विधाय इत्यर्थः। अमुम् आपुः एवं विदिस्य हरेः विद्यमानं लोकं प्रापुः वैकुण्ठं प्राप्तवन्तः इति उक्तम्। एवञ्च वैकुण्ठस्य प्राप्तिकारणं किं? भगवद्ध्यानम्। अनन्यभक्त्या भगवद्ध्यानम्। अनन्यभक्त्या भगवद्ध्यानं यदि क्रियते तर्हि किमुपलभ्यते? तस्यैव ध्यानेन तस्यैव विष्णोः लोकः उपलभ्यते इति अत्र उक्तम्। अतः परं पदं वैष्णवमामनन्ति तद्यन्नेति नेति इत्ये अतत् उत्सिसृक्षवः विसृज्य दौरात्म्यमनन्यसौहृद हृदोपगुह्यापुः अमुं पदे पदे हरये नमः। एतत् सर्वं वेदव्यासैः कथमुक्तम्? मधुरया गिरा वल्गुवाक्यया उदमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यतीः अधरसीधुना आप्याययस्वनः तव कथामृतं तप्तजीवनं कथमस्ति एतत् पश्यतु। अतएव इदं वाक्यं वर्तते किल, तव कथामृतं तप्तजीवनम् इति वर्तते। ये संसारे तप्ताः भवन्ति ते किं कुर्वन्ति? इस्कान् प्रति आगमिष्यन्ति। कुतः? तव कथामृतं तप्तजीवनं तप्तानां पुरुषाणां पुनः जीवनं प्रयच्छति। अतएव अत्र आगत्य श्रीकृष्णस्य कथामृतं ते पिबन्ति। तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहम्। भगवत्कथाश्रवणेन किम् अस्माकं लाभः, किं प्रयोजनं? कल्मषापहम्। अस्मासु ये दोषाः अन्तर्निहिताः ते सर्वे दोषाः भगवत्कथामृतस्य आस्वादनेन नाशोन्मुखाः भविष्यन्ति, निर्गच्छन्ति, निस्सारयन्ति। तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहम्। अनन्तरं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः। Not only 1 or 2 or 3 persons, crores together persons, bhaktas are taking this Krishna Kathamrutam. Haraye Namaha. Haraye Namaha. हरये नमः। धन्यवादः आचार्य। धन्यवादः आचार्य। Tulsi. And recording. My internet is not good now. Tulsi You Namakirti. are both. धन्यवादः. धन्यवादः. हरये नमः. धन्यवादः.